अथ सर्वरोगहरं श्रीमाहेश्वरकवचं राजोवाच अगन्यासु यदुक्तो भो महेशाक्षरसंयुतः विधानं कीदृशं तस्य कर्तव्यः केन हेतुना तद्वदस्व महाभाग विस्तरेण मामग्रतः। ओम श्री शिवाय नमः। आज आप दिव्य सर्व रोग और सर्व व्याधि सिद्ध कवच श्रवण करने वाले हैं, जो कि बड़ा ही दिव्य कवच माना जाता है। इस कवच को लगातार पाठ करने से या श्रवण करने से समस्त प्रकार की रोग व्याधि शांत हो जाती है। नकारात्मक ऊर्जा के प्रभाव के कारण होने वाली व्याधियां तुरंत ही समाप्त हो जाती हैं। भगवान शिव की कृपा से दारिद्रता हमारे घर से दूर होती है। मन की, तन की और घर की नकारात्मक ऊर्जा का नाश होता है। चलिए भगवान शिव का यह दुर्लभ कवच श्रवण करते हैं और भगवान से प्रार्थना करते हैं कि हमारे जीवन से समस्त प्रकार के संकट, विघ्न, विपत्ति, व्याधि, रोग दोष, ग्रह बाधा समाप्त हो जाए। सुनते रहिए और भगवान की कृपा प्राप्त करिए। अथ सर्वरोगहरं श्रीमाहेश्वरकवचं राजोवाच अगन्यासु यदुक्तो भो महेशाक्षरसंयुतः विधानं कीदृशं तस्य कर्तव्यः केन हेतुना तद्वदस्व महाभाग विस्तरेण मामग्रतः। भृगुरुवाच कवचं माहेश्वरं राजन् देवैरपि सुदुर्लभं यः करोति स्वगात्रेषु भूतात्मा स भवेन्नरः कृत्वा नाशमिमं यस्तु संग्रामं प्रविशेन्नरः न सरास्तोमरास्तस्य खङ्गशक्तिपरस्वधाः प्रभवन्ति रिपोः क्वापि भवेच्छिव पराक्रमः व्याधिग्रस्तस्तु यः कश्चित् कारयेच्चैव मार्जनम् एकादश कुशैः साग्रैर्मुक्तो भवति नान्यथा न भूता न पिशाचाश्च कूष्माण्डा न विनायकाः शिवस्मरणमात्रेण न विशन्ति कलेवरं विनियोगः। ॐ नमः पञ्चवक्राय शशिसोमार्कनेत्राय भयार्तानां भयाय मम सर्वगात्र रक्षार्थे विनियोगः। कवचम् ॐ ह्रौं ह्रां हं मन्त्रेणानेन वृषगोमय भस्मनाम् आमन्त्रय ललाटे तिलकमादाय पठे त्राहि मां देव दुष्प्रेक्ष शत्रूणां भयवर्धन। ॐ स्वच्छन्द भैरवः प्राच्या माग्नेयां शिखिलोचनः भूतेषु दक्षिणे भागे नैऋत्यां भीमदर्शनः वारुण्यां वृषकेतुश्च वायौ रक्षतु शङ्करः दिगवासा सौम्यतो नित्य मैशान्यां मदनान्तकः वामदेवोर्ध्वतो रक्षे दधो रक्षे त्रिलोचनः पुरारिः पुरुतः पातु कपरदी पातु पृष्ठतः विश्वेशो दक्षिणे भागे वामे कालीपतिः सदा महेश्वरः शिरो भागे भवो भाले सदैव तु भ्रुवोर्मध्ये महातेजात् स्विन्नेत्रो नेत्रयोर्द्वयोः पिनाकी नासिकादेशे कर्णयोर्गिरिजापतिः उग्रः कपोलयो रक्षेन् मुखदेशे महाभुजः जिह्वायामन्धकध्वंसी दन्तान् रक्षतु मृत्युजित नीलकण्ठः सदा कण्ठे पृष्ठे कामाङ्गनाशनः त्रिपुरान्तकः
त्रिपुरारिः स्कन्धदेशे बाह्योश्च चन्द्रशेखरः हस्तिर्चर्मधरो हस्ते नखाङ्गुलिषु शूलभृत भवानीशः पातु हृदि पातूदरकटीम्रडः उदे लिङ्गे च मेढ्रे च नाभौ च प्रमथाधिपः जङ्घोरुचरणे भीमः शरवाङ्गे केशवप्रियः रोमकूपे विरूपाक्षः सद्दस्पर्शे च योगवित् रक्तमज्जावसामांस शुक्रे वयशुगणार्चितः प्राणापानसमानेषु दानव्यानेषु धूर्जटिः रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन यत् तत् सर्वे रक्ष मे देव व्याधिर्दुर्गज्वरादितः कार्म्यं कर्म त्विदं प्राज्ञै दीपं प्रज्वाल्य सर्पिषा निवेद्य शिखिनेत्राय वारयेत्तु ह्युदं मुखं ज्वरदाह परिक्रान्तं तथान्व्याधि संयुतं कुशैशं मार्ज क्षिपेदीपशिखां ज्वरम् ऐकाहिकं द्वाहिकं वा तृतीयकचतुर्थकं वातपित्तकफोद्भूतं सन्निपातोग्रतेजसम् अन्यं दुःखदुराधरस कर्मजं चाभिचारिकं धातुस्थं कफसम्मिश्रं विषमं कामसम्भवं भूताभिसङ्गसंसर्गं भूतचेष्टादिसंस्थितं शिवाज्ञां घोरमन्त्रेण पूर्वव्रत्यं स्वयं स्मर त्यज देहं मनुष्यस्य दीपं गच्छ महाज्वर कृतं तु कवचं दिव्यं सर्वव्याधिभयार्दनं न बाधन्ते व्याधयस्तं बालग्रहभयानि च लूताविस्फोटकं घोरं शिरोर्तिच्छर्दिविग्रहं कामलां चैकासां च गुणमास्मरी भगन्धराः शूलोन्मादं च हृद्रोग प्रतिपाण्डुविद्रधिम् अतिसारादिरोगांश्च डाकनीपीडकग्रहान् पामाविचर्चिकादद्रु कुष्ठव्याधिविसार्दनम् स्मरणान्नाशयत्तासु कवचं शूलपाणिनः यस्तु स्मरति नित्यं वै यस्तु धारयणे नरः समुक्तः सर्वपापेभ्यो वसे शिवपुरे चिरं संख्याव्रतस्य दानस्य यज्ञस्यातीह शास्त्रतः न संख्या विद्यते शम्भो कवचस्मरणाद्यतः तस्मात् सम्यगिदं सर्वैः सर्वकामफलप्रदं श्रोतव्यं सततं भक्त्या कवचं सर्वकामिकं लिखितं तिष्ठते यस्य गृहे सम्यगनुत्तमं न तत्र कलहोद्वेगो नाकालमरणं भवे नाल्पप्रजा स्त्रियस्तत्र न दौर्भाग्यं समाश्रितः तस्मान्माहेश्वरं नाम कवचं देवगणार्चितं श्रोतव्यं पठितव्यं च मन्तव्यं भावुकप्रदं श्रीमाहेश्वर कवचं सर्वव्याधिनिषूदनं यः पठेत्तु नरो नित्यं स व्रजेच्चाङ्करं पुराम् इति सर्वव्याधिहरं श्रीमाहेश्वर कवचं सम्पूर्णम् अथ सर्वरोगहरं श्रीमाहेश्वर कवचं राजोवाच अगन्यासु यदुक्तो भो महेशाक्षरसंयुतः विधानं कीदृशं तस्य कर्तव्यः केन हेतुना तद्वदस्व महाभाग विस्तरेण मामग्रतः भृगुरुवाच कवचं माहेश्वरं राजन् देवैरपि सुदुर्लभं यः करोति स्वगात्रेषु पूतात्मा स भवेन्नरः कृत्वा
दृष्ट्वा नासमिमं यस्तु संग्रामं प्रविशेन्नरः न सरास्तोमरास्तस्य खङ्गशक्तिपरस्वधाः प्रभवन्ति रिपोः क्वापि भवेच्छिव पराक्रमः व्याधिग्रस्तस्तु यः कश्चित् कारयेच्चैव मार्जनम् एकादशकुशैः साग्रैर्मुक्तो भवति नान्यथा न भूता न पिशाचाश्च कूष्माण्डा न विनायकाः शिवस्मरणमात्रेण न विसन्ति कलेवरं विनियोगः ॐ नमः पञ्चवक्राय शशिशोमार्कनेत्राय भयार्तानां भयाय मम सर्वगात्र रक्षार्थे विनियोगः कवचम् ॐ ह्रौं ह्रां हं मन्त्रेणानेन वृषगोमय भस्मनाम् आमन्त्रय ललाटे तिलकमादाय पठे त्राहि मां देव दुष्प्रेक्ष शत्रूणां भयवर्धन ॐ स्वच्छन्द भैरवः प्राच्या माग्नेयां शिखिलोचनः भूतेषु दक्षिणे भागे नैऋत्यां भीमदर्शनः वारुण्यां वृषकेतुश्च वायौ रक्षतु शङ्करः दिगवासा सौम्यतो नित्य मैशान्यां मदनान्तकः वामदेवोर्ध्वतो रक्षे दधो रक्षे त्रिलोचनः पुरारिः पुरुतः पातु कपरदी पातु पृष्ठतः विश्वेशो दक्षिणे भागे वामे कालीपतिः सदा महेश्वरः शिरो भागे भवो भाले सदैव तु भ्रुवोर्मध्ये महातेजा स्विन्नेत्रो नेत्रयोर्द्वयोः पिनाकी नासिका देशे कर्णयोर्गिरिजापतिः उग्रः कपोलयो रक्षेन् मुखदेशे महाभुजः जिह्वायामन्धकध्वंसी दन्तान् रक्षतु मृत्युजित नीलकण्ठः सदा कण्ठे पृष्ठे कामाङ्गनाशनः त्रिपुरारिः स्कन्धदेशे बाह्योश्च चन्द्रशेखरः हस्तिर्चरमधरो हस्ते नखाङ्गुलिशूलभृत भवानीशः पातु हृदि पातूदरकटीमृडः उदे लिङ्गे च मेढ्रे च नाभौ च प्रमथाधिपः जङ्घोरुचरणे भीमः शरवाङ्गे केशवप्रियः रोमकूपे विरूपाक्षः सद्दस्पर्शे च योगवित् रक्तमज्जावसामांस शुक्रे वशुगणार्चितः प्राणापानसमानेषु दानव्यानेषु धूर्जटिः रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन यत् तत् सर्वे रक्ष मे देव व्याधिर्दुर्गज्वरादितः कार्म्यं कर्म त्विदं प्राज्ञै दीपं प्रज्वाल्य सर्पिषा निवेद्य शिखिनेत्राय वारयेत्तु ह्युदं मुखं ज्वरदाह परिक्रान्तं तथान्व्याधि संयुतं कुशैशं मार्ज सम्मार्ज क्षिपे दीपशिखां ज्वरम् ऐकाहिकं द्वाहिकं वा तृतीयकचतुर्थकं वातपित्तकफोद्भूतं सन्निपातोग्रतेजसम् अन्यं दुःखदुराधरस कर्मजं चाभिचारिकं धातुस्थं कफसम्मिश्रं विषमं कामसम्भवं भूताभिसङ्गसंसर्गं भूतचेष्टादिसंस्थितं शिवाज्ञां घोरमन्त्रेण पूर्वव्रत्यं स्वयं स्मर त्यज देहं मनुष्यस्य दीपं गच्छ
विनमच्छ महाज्वर कृतं तु कवचं दिव्यं सर्वव्याधिभयार्दनं न बाधन्ते व्याधयस्तं बालग्रहभयानि च लूताविस्फोटकं घोरं शिरोर्तिच्छर्दिविग्रहं कामलां चैकासां च गुणमास्मरी भगन्धराः शूलोन्मादं च हृद्रोग प्रतिपाण्डुविद्रधिम् अतिसारादिरोगांश्च डाकनीपीडकग्रहान् पामाविचर्चिकादद्रु कुष्ठव्याधिविसार्दनम् स्मरणान्नाशयत्तासु कवचं शूलपाणिनः यस्तु स्मरति नित्यं वै यस्तु धारयणे नरः समुक्तः सर्वपापेभ्यो वसे शिवपुरे चिरं संख्याव्रतस्य दानस्य यज्ञस्यातीह शास्त्रतः न संख्या विद्यते शम्भो कवचस्मरणाद्यतः तस्मात् सम्यगिदं सर्वैः सर्वकामफलप्रदं श्रोतव्यं सततं भक्त्या कवचं सर्वकामिकं लिखितं तिष्ठते यस्य गृहे सम्यगनुत्तमं न तत्र कलहोद्वेगो नाकालमरणं भवे नाल्पप्रजा स्त्रियस्तत्र न दौर्भाग्यं समाश्रितः तस्मान्माहेश्वरं नाम कवचं देवगणार्चितं श्रोतव्यं पठितव्यं च मन्तव्यं भावुकप्रदं श्रीमाहेश्वर कवचं सर्वव्याधिनिषूदनं यः पठेत्तु नरो नित्यं स व्रजेच्छाङ्करं पुराम् इति सर्वव्याधिहरं श्रीमाहेश्वर कवचं सम्पूर्णम् अथ सर्वरोगहरं श्रीमाहेश्वर कवचं राजोवाच अगन्यासु यदुक्तो भो महेशाक्षरसंयुतः विधानं कीदृशं तस्य कर्तव्यः केन हेतुना तद्वदस्व महाभाग विस्तरेण मामग्रतः भृगुरुवाच कवचं माहेश्वरं राजन् देवैरपि सुदुर्लभं यः करोति स्वगात्रेषु पूतात्मा स भवेन्नरः कृत्वा न्यासमिमं यस्तु संग्रामं प्रविशेन्नरः न सरास्तोमरास्तस्य खङ्गशक्तिपरस्वधाः प्रभवन्ति रिपोः क्वापि भवेच्छिव पराक्रमः व्याधिग्रस्तस्तु यः कश्चित् कारयेच्चैव मार्जनम् एकादशकुशैः साग्रैर्मुक्तो भवति नान्यथा न भूता न पिशाचाश्च कूष्माण्डा न विनायकाः शिवस्मरणमात्रेण न विसन्ति कलेवरं विनियोगः ॐ नमः पञ्चवक्त्राय शशिशोमार्कनेत्राय भयार्तानां भयाय मम सर्वगात्र रक्षार्थे विनियोगः कवचम् ॐ ह्रौं ह्रां हं मन्त्रेणानेन वृषगोमय भस्मनाम् आमन्त्रय ललाटे तिलकमादाय पठेत् त्राहि मां देव दुष्प्रेक्ष शत्रूणां भयवर्धन ॐ स्वच्छन्द भैरवः प्राच्या माग्नेयां शिखिलोचनः भूतेषु दक्षिणे भागे नैऋत्यां भीमदर्शनः वारुण्यां वृषकेतुश्च वायौ रक्षतु शङ्करः दिगवासा सौम्यतो नित्य मैशान्यां मदनान्तकः वामदेवोर्ध्वतो रक्षे दधो रक्षे त्रिलोचनः पुरारिः पुरुतः पातु कपरदी पातु पृष्ठतः विश्वेशो दक्षिणे भागे वामे कालीपतिः सदा महेश्वरः शिरो
भागे भवो भाले सदैव तु भ्रुवोर्मध्ये महातेजा स्विन्नेत्रो नेत्रयोर्द्वयोः पिनाकी नासिका देशे कर्णयोर्गिरिजापतिः उग्रः कपोलयोरच्छेन् मुखदेशे महाभुजः जिह्वायामन्धकध्वंसी दन्तान् रक्षतु मृत्युजित नीलकण्ठः सदा कण्ठे पृष्ठे कामाङ्गनाशनः त्रिपुरारिः स्कन्धदेशे बाह्योश्च चन्द्रशेखरः हस्तिर्चर्मधरो हस्ते नखाङ्गुलिशूलभृत भवानीशः पातु हृदि पातूदरकटीमृडः उदे लिङ्गे च मेढ्रे च नाभौ च प्रमथाधिपः जङ्घोरुचरणे भीमः शरवाङ्गे केशवप्रियः रोमकूपे विरूपाक्षः सद्दस्पर्शे च योगवित् रक्तमज्जावसामांस शुक्रेवशुगणार्चितः प्राणापानसमानेषु दानव्यानेषु धूर्जटिः रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन यत् तत् सर्वे रक्ष मे देव व्याधिर्दुर्गज्वरादितः कार्म्यं कर्म त्विदं प्राज्ञै दीपं प्रज्वाल्य सर्पिषा निवेद्य शिखिनेत्राय वारयेत्तु युदं मुखं ज्वरदाह परिक्रान्तं तथान्व्याधि संयुतं कुशैशं मार्ज क्षिपेदीपशिखां ज्वरम् ऐकाहिकं द्वाहिकं वा तृतीयकचतुर्थकं वातपित्तकफोद्भूतं सन्निपातोग्रतेजसम् अन्यं दुःखदुराधरस कर्मजं चाभिचारिकं धातुस्थं कफसम्मिश्रं विषमं कामसम्भवं भूताभिसङ्गसंसर्गं भूतचेष्टादिसंस्थितं शिवाज्ञां घोरमन्त्रेण पूर्वव्रत्यं स्वयं स्मर त्यजदेहं मनुष्यस्य दीपं गच्छ महाज्वर कृतं तु कवचं दिव्यं सर्वव्याधिभयार्दनं न बाधन्ते व्याधयस्तं बालग्रहभयानि च लूताविस्फोटकं घोरं शिरोर्तिच्छर्दिविग्रहं कामलां चैकासां च गुणमास्मरी भगन्धराः शूलोन्मादं च हृद्रोग क्रतिपाण्डुविद्रधिम् अतिसारादिरोगांश्च डाकनीपीडकग्रहान् वामाविचर्चिकादद्रु कुष्ठव्याधिविसार्दनम् स्मरणान्नाशयत्तासु कवचं शूलपाणिनः यस्तु स्मरति नित्यं वै यस्तु धारयणे नरः समुक्तः सर्वपापेभ्यो वसे शिवपुरे चिरं संख्याव्रतस्य दानस्य यज्ञस्यातीह शास्त्रतः न संख्या विद्यते शम्भो कवचस्मरणाद्यतः तस्मात् सम्यगिदं सर्वैः सर्वकामफलप्रदं श्रोतव्यं सततं भक्त्या कवचं सर्वकामिकं लिखितं तिष्ठते यस्य गृहे सम्यगनुत्तमं न तत्र कलहोद्वेगो नाकालमरणं भवे नाल्पप्रजा स्त्रियस्तत्र न दौर्भाग्यं समाश्रितः तस्मान्माहेश्वरं नाम कवचं देवगणार्चितं श्रोतव्यं पठितव्यं च मन्तव्यं भावुकप्रदं श्रीमाहेश्वर कवचं सर्वव्याधिनिषूदनं यः पठेत्तु नरो नित्यं स व्रजेच्छाङ्करं पुराम् इति सर्वव्याधिहरं श्रीमाहेश्वर कवचं सम्पूर्णम् अथ सर्वरोगहरं श्रीमाहेश्वर कवचं राजोवाच अगन्यासु यदुक्त
युक्तो भो महेशाक्षर संयुतः विधानं कीदृशं तस्य कर्तव्यः केन हेतुना तद्वदस्व महाभाग विस्तरेण मामग्रतः। भृगुरुवाच कवचं माहेश्वरं राजन् देवैरपि सुदुर्लभं यः करोति स्वगात्रेषु पूतात्मा स भवेन्नरः। कृत्वा न्यासमिमं यस्तु संग्रामं प्रविशेन्नरः न सरास्तोमरास्तस्य खङ्गशक्तिपरस्वधाः प्रभवन्ति रिपोः क्वापि भवेच्छिव पराक्रमः। व्याधिग्रस्तस्तु यः कश्चित् कारयेच्चैव मार्जनम् एकादश कुशैः साग्रैर्मुक्तो भवति नान्यथा न भूता न पिशाचाश्च कूष्माण्डा न विनायकाः शिवस्मरणमात्रेण न विशन्ति कलेवरं विनियोगः। ॐ नमः पञ्चवक्त्राय शशिशोमार्कनेत्राय भयार्तानां भयाय मम सर्वगात्र रक्षार्थे विनियोगः। कवचम् ॐ ह्रौं ह्रां हं मन्त्रेणानेन वृषगोमय भस्मनाम् आमन्त्रय ललाटे तिलकमादाय पठेत्। त्राहि मां देव दुष्प्रेक्ष शत्रूणां भयवर्धन। ॐ स्वच्छन्द भैरवः प्राच्या माग्नेयां शिखिलोचनः भूतेषु दक्षिणे भागे नैऋत्यां भीमदर्शनः वारुण्यां वृषकेतुश्च वायौ रक्षतु शङ्करः। दिगवासा सौम्यतो नित्य मैशान्यां मदनान्तकः वामदेवोर्ध्वतो रक्षे दधो रक्षे त्रिलोचनः। पुरारिः पुरुतः पातु कपरदी पातु पृष्ठतः विश्वेशो दक्षिणे भागे वामे कालीपतिः सदा महेश्वरः शिरो भागे भवो भाले सदैव तु भ्रुवोर्मध्ये महातेजा स्विन्नेत्रो नेत्रयोर्द्वयोः पिनाकी नासिकादेशे कर्णयोर्गिरिजापतिः उग्रः कपोलयो रक्षेन् मुखदेशे महाभुजः जिह्वायामन्धकध्वंसी दन्तान् रक्षतु मृत्युजित नीलकण्ठः सदा कण्ठे पृष्ठे कामाङ्गनाशनः त्रिपुरारिः स्कन्धदेशे बाह्योश्च चन्द्रशेखरः हस्तिर्चर्मधरो हस्ते नखाङ्गुलिषु शूलभृत भवानीशः पातु हृदि पातूदरकटिमृडः उदे लिङ्गे च मेढ्रे च नाभौ च प्रमथाधिपः जङ्घोरुचरणे भीमः शरवाङ्गे केशवप्रियः रोमकूपे विरूपाक्षः सद्दस्पर्शे च योगवित् रक्तमज्जावसामांस शुक्रे वशुगणार्चितः प्राणापानसमानेषु दानव्यानेषु धूर्जटिः रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन यत् तत् सर्वे रक्ष मे देव व्याधिर्दुर्गज्वरादितः कार्म्यं कर्म त्विदं प्राज्ञै दीपं प्रज्वाल्य सर्पिषा निवेद्य शिखिनेत्राय वारयेत्तु युदं मुखं ज्वरदाह परिक्रान्तं तथान् व्याधि संयुतं कुशैशं मार्ज सम्मार्ज क्षिपेदीपशिखां ज्वरम् ऐकाहिकं द्वाहिकं वा तृतीयकचतुर्थकं वातपित्तकफोद्भूतं सन्निपातोग्रतेजसम् अन्यं दुःखदुराधरस कर्मजं चाभिचारिकं धातुस्थं कफस
सम्मिश्रं विषमं कामसम्भवं भूताभिसङ्गसंसर्गं भूतचेष्टादिसंस्थितं शिवाज्ञां घोरमन्त्रेण पूर्वव्रत्यं स्वयं स्मर त्यजदेहं मनुष्यस्य दीपं गच्छ महाज्वर कृतं तु कवचं दिव्यं सर्वव्याधिभयार्दनं न बाधन्ते व्याधयस्तं बालग्रहभयानि च लूताविस्फोटकं घोरं शिरोर्तिच्छर्दिविग्रहं कामलां चैकासां च गुणमास्मरी भगन्धराः शूलोन्मादं च हृद्रोगाय क्रतिपाण्डुविद्रधिम् अतिसारादिरोगांश्च डाकनीपीडकग्रहान् पामाविचर्चिकादद्रु कुष्ठव्याधिविसार्दनम् स्मरणान्नाशयत्तासु कवचं शूलपाणिनः यस्तु स्मरति नित्यं वै यस्तु धारयणे नरः समुक्तः सर्वपापेभ्यो वसे शिवपुरे चिरं संख्याव्रतस्य दानस्य यज्ञस्यातीह शास्त्रतः न संख्या विद्यते शम्भो कवचस्मरणाद्यतः तस्मात् सम्यगिदं सर्वैः सर्वकामफलप्रदं श्रोतव्यं सततं भक्त्या कवचं सर्वकामिकं लिखितं तिष्ठते यस्य गृहे सम्यगनुत्तमं न तत्र कलहोद्वेगो नाकालमरणं भवे नाल्पप्रजा स्त्रियस्तत्र न दौर्भाग्यं समाश्रितः तस्मान्माहेश्वरं नाम कवचं देवगणार्चितं श्रोतव्यं पठितव्यं च मन्तव्यं भावुकप्रदं श्रीमाहेश्वर कवचं सर्वव्याधिनिषूदनं यः पठेत्तु नरो नित्यं स व्रजेच्छाङ्करं पुराम् इति सर्वव्याधिहरं श्रीमाहेश्वर कवचं सम्पूर्णम्।